श्री विश्वशांति महेश्वर स्वामिने नमः। महाशिवयात्राः पर्वणकाले अन्योन्य ब्राह्मणमुखेन च एकवार रुद्रपारायण पूर्वकं पूर्वे पंचामृत स्नानाख्यं कर्म करिष्ये। आप्यायस्येति क्षीरम्। स्वसमेदते विश्वतः सोमवृष्टियं भवावाचस्य संगते शुश्रेण स्नपयामि सत्यो जातं प्रपद्यामि सत्यो जाताय वै नमो नमः। भवे भवेनादि भवे भवस्त्वमान् भवोद्भवाय नमः। ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतनमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्म शिवो मे अस्तु सदा शिवो। श्री विश्वशांत महेश्वर स्वामिने नमः। क्षीरस्नानं समर्पयामि। शन्नो मित्रस्यं वरुणः शन्नो भवत्पर्यः शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि व्रतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्तिः शान्तिः शान्तिः। दधिक्रावण्णो इति दधिः।